वर्धयन्ति। नमो गंगाय मुनयोः नमो गंगाय मुनयोः मुनिभ्यश्च मुनिभ्यश्च नमो नमो गंगाय मुनयोः नमो नमो गंगाय मुनयोः मुनिभ्यश्च नमः मुनिभ्यश्च नमः। संध्यायै नमः संध्यायै नमः सावित्र्यै नमः सावित्र्यै नमः गायत्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सरस्वत्यै नमः सर्वाभ्यो देवताभ्यो नमः सर्वाभ्यो देवताभ्यो नमः देवेभ्यो नमः देवेभ्यो नमः अर्षिभ्यो नमः अर्षिभ्यो नमः गुरुभ्यो नमः गुरुभ्यो नमः मुनिभ्यो नमः मुनिभ्यो नमः पितृभ्यो नमः पितृभ्यो नमः कामोकार्षीन् नमो नमः कामोकार्षीन् नमो नमः मन्युरकार्षीन् नमो नमः मन्युरकार्षीन् नमो नमः पृथिव्यापस्तेजो पृथिव्यापस्तेजो वायुराकाशात् वायुराकाशात् ॐ नमो भगवते ॐ नमो भगवते वासुदेवाय वासुदेवाय यागुं सदा सर्वभूतानि सर्वभूतानि चराणि चराणि स्थावराणि च सायं प्रातः नमस्यन्ति नमस्यन्ति सामा संध्या अभिरक्षतु अभिरक्षतु शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुः विष्णोश्च हृदयगुं शिवः यथा शिवमयो विष्णुः एवं विष्णुमयः शिवः यथा अन्तरं न पश्यामि तथा मे स्वस्तिरायुषि नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। उत्तमे शिखरे जाते भूम्यां पर्वतमूर्धनि ब्राह्मणेभ्यः अभ्यनुज्ञाता गच्छ देवी यथा सुखं स्तुतो मया वरदा वेदमाता प्रचोदयन्ति पवने द्विजाता आयुः पृथिव्यां द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा प्रजातुं ब्रह्मलोकं नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षी शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः। इदं द्यावा पृथिवी सत्यमस्तु पितर्मातः यदि होपब्रुवेवाम् भूतं देवानाम् अवमे अवोभिः विद्यामेषं वृजनं जीरदानुं आकाशात् पतितन्तोयम् यथा गच्छति सागरम् सर्वदेव नमस्कारः केशवम् प्रतिगच्छति सर्ववेदेषु यत्पुण्यम् सर्वतीर्थेषु यत्फलम् तत्फलम् पुरुष आप्नोति स्तुत्वा देवम् जनार्दनम् श्रीस्तुत्वा देवम् जनार्दन ओं नम इति वासनात् वासुदेवस्य वासितन्ते जगत्त्रयम् सर्वभूत निवासोऽसि श्रीवासुदेव नमोऽस्तु ते। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। వైశ్వామిత్ర ఆఘమర్షణ కౌశిక, ఇక్కడ ఎవరి గోత్రం ప్రకారం వచ్చే ఋషులు వాళ్ళు చెప్పుకోవాలి. త్రియారుషేయ ప్రవరాన్విత కౌశికస గోత్ర, ఇక్కడ మీ గోత్రం చెప్పుకోవాలి. ఆపస్తంభ సూత్ర కృష్ణ యజుస్సాఘాధ్యాయి సుబ్బరామ సోమయాజి శర్మ, ఇక్కడ మీ పేరు చెప్పుకోవాలి. అహంభో అభివాదయే. ఓం కేశవాయ స్వాహ. ఓం కేశవాయ స్వాహ. ఓం నారాయణాయ స్వాహ. ఓం నారాయణాయ స్వాహ. ఓం మాధవాయ స్వాహ. ఓం మాధవాయ స్వాహ. ఓం గోవిందాయ నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. ఓం విష్ణవే నమః. ఓం మధుసూదనాయ నమః. ఓం మధుసూదనాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం వామనాయ నమః. ఓం వామనాయ నమః. ఓం శ్రీధరాయ నమః. ఓం శ్రీధరాయ నమః. ఓం హృషీకేశాయ నమః. ఓం హృషీకేశాయ నమః. ఓం పద్మనాభాయ నమః. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. ఓం దామోదరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం సంకర్షణాయ నమః. ఓం వాసుదేవాయ నమః. ఓం వాసుదేవాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం అనిరుద్ధాయ నమః. ఓం అనిరుద్ధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం అధోక్షజాయ నమః. ఓం అధోక్షజాయ నమః. ఓం నారసింహాయ నమః. ఓం నారసింహాయ నమః. ఓం అచ్యుతాయ నమః. ఓం అచ్యుతాయ నమః. ఓం జనార్దనాయ నమః. ఓం జనార్దనాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం హరయే నమః. ఓం హరయే నమః. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణాయ నమః. ఆబ్రహ్మలోకాత్ ఆశేషాత్ ఆలోకా లోకపర్వతాత్ ఏ సంతి బ్రాహ్మణా దేవాః తేభ్యో నిత్యం నమో నమః. సంధ్యాదేవి నమో నమః. గురుబ్రహ్మ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि। एतत्फलम् श्री परमेश्वरार्पणमस्तु।